सहसाव्यापय सर्वकर्माणि साधय साधय स्वाहा। এর থেকে আসতে হবে না। ওম বিষ্ণু ওম বিষ্ণু নমো অগ্নিয়ায় দেবতায় গচ্ছতি গচ্ছতা ইয়া গচ্ছতি ইয়া গচ্ছতি ইয়া গচ্ছতা ইয়া তিষ্ঠতি ইয়া তিষ্ঠতি ইয়া সন্নি রোজ্জাতমচ্ছাধীশ্বরং ভূতং মম পূজা কিন্নিতং ওম স্বাগতম ওম সুস্বাগতম স্থিরো ভব। ওম এতে গন্ধপুষ্পে নমঃ সন্নিলায় নমঃ एते गन्धपुष्पे सन्निलाय नमः एते अस्मिन् पुरन्दराय नमः एते अस्मिन् ईशानाय नमः एते अस्मिन् महालक्ष्याय नमः एते अस्मिन् हलेश्वर प्रियेभ्यो नमः एते अस्मिन् सत्यशक्तिभ्यो नमः एते अवक्तक्लिङ्गकराताय नमः। ओम इति गन्धपुष्पे नमः ओम नमः चेत्यङ्गलहराय देवगापय सर्वकर्माणि साधय साधय स्वाहा। ओम वांगे तस्मै अष्टविंशति सज्जा उरुम्बर समिद्भो नमः वांगे तस्मै अष्टविंशति सज्जा उरुम्बर समिद्भो नमः वांगे तस्मै अष्टविंशति सज्जा उरुम्बर समिद्भो नमः एते अस्मिन् अष्टविंशति सज्जा उरुम्बर समिद्भो नमः एते गन्धपुष्पे एतत्प्रतिपददेवाय विष्णवे नमः सम्प्रदानाय विष्णवे नमः विष्णु विष्णुं तत्सदनुमद्दा भाद्रमासि ओम सिंह राशि स्थिते भास्करे शुक्लपक्षे ओम चतुर्थी तिथौ वास्तवत्ता सौरभ कुमार देव शर्मा श्री विष्णु प्रीतिगमा वास्तवत्ता राम प्रसाद देव शर्मा श्री विष्णु प्रीतिगमा वास्तवत्ता सनातन धारादासा मत संकल्पिता बालीगुड़ी युवक संग्रह ग्रामवासिनां पूज्यगिनां गणेशादि पंचदेवता सहित वार्षिक सहस्रनाम सहस्रनाम दासेस्त सार्वजनीय ओम सिद्धिदाता गणेशाय पूजित वासरे ओम सहित राम ओम प्रीतये तद् विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरातं प्रीतये सारसैति मन्त्रेण प्रत्येकनैकतन परिधनं मम महानकूर्विया। ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः ओम राम विष्णवे ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः इदं विष्णवे ओम विष्णु तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः ओम राम विष्णवे ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः इदं विष्णवे ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः ओम स्वाहा ओम इदं विष्णवे ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः ओम स्वाहा ओम इदं विष्णवे ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः ओम इदं विष्णवे ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः ओम इदं विष्णवे ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः ओम स्वाहा ओम इदं विष्णवे ओम तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं दिव्या चक्षुरात्मनश्चाः इदं विष्णवे ओम भूः स्वाहा अग्नये ओम भुवः स्वाहा वायवे ओम भूर्भुवः स्वाहा ओम निवाय सूर्येभ्यः इदं पोषित इदं पोषित इदं पोषित भो भो भगवान भो भो भगवान भो भो भगवान। जय श्री गणेश। वांगे तस्मै अष्टविंशति सज्जा बिल्लपत्र समिद्भो नमः वांगे तस्मै अष्टविंशति सज्जा बिल्लपत्र समिद्भो नमः वांगे तस्मै अष्टविंशति सज्जा बिल्लपत्र समिद्भो नमः एते गन्धपुष्पे अष्टविंशति सज्जा बिल्लपत्र समिद्भो नमः एतद्धरिपतदेवाय विष्णवे नमः सम्प्रदानाय नमः ओम क्रीं दक्षिणकालिका देव्यै नमः ओम विष्णु विष्णुनां तस्सदनुनद्दा ओम भद्रमासि सिंह राशि स्थिते भास्करे शुक्लपक्षे ओम चतुर्थी तिथौ वास्तवत्तं सौरभ कुमार देव शर्मणा वास्तवत्त राम प्रसाद देव शर्मणा श्री विष्णु प्रीतिकामा कास्तवत्ता ओम सनातन धारादास मत्संकल्पिता बालीगुड़ी युवक संग्राम ब्रह्मवासिनां पूज्यगिनां गणेशादि पंचदेवता सहितां ओम वार्षिक सहस्रनाम गोत्रस्य सहस्रनाम दासस्य सार्वजनीनां ओम नमः प्रीतये जयन्ती मंगलाकाली भद्रकाली कपालिनी दुर्गा शिवा क्षमादात्री सहस्र नमस्ते ओम सहसाइति एकदिनमस्ते मन्दिरं कोटितनं मम महानकूर्विया। ओम जयन्ती मंगलाकाली भद्रकाली कपालिनी दुर्गा शिवा। সমাধাত্রী সহস্র নমস্তুতে স্বাহা। ওম ক্রিং দুর্গায় ওম চণ্ডী মঙ্গলা কালী ভদ্রকালী কপালিনী দুর্গা শিবা সমাধাত্রী সহস্র নমস্তুতে স্বাহা। ওম দুর্গায় ওম চণ্ডী মঙ্গলা কালী ভদ্রকালী কপালিনী দুর্গা শিবা সমাধাত্রী সহস্র নমস্তুতে স্বাহা। ওম দুর্গায় ওম জয়ন্তী মঙ্গলা।